राम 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 सर्वेभ्यः। गत वर्गे वयं सप्तम अष्टम नवम पाठानाम् अन्वयक्रमं दृष्टवन्तः। अद्य दशम पाठस्य अन्वयक्रमम् एवमेव समस्याः इति यः भागः अस्ति तं भागं पश्यामः। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। ब्रवीमि संस्कृतं वाचा, ध्यायामि संस्कृतं हृदा, कुर्वे सेवाञ्च कायेन वन्दे संस्कृतमातरम्। यो नरः संस्कृतव्योम्नि ह्यालयं रमते मुदा, संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। सर्वेषां हार्दं स्वागतम्। आदौ शब्दरूपाणि पश्यामः। तत्र गच्छत् इति शब्दं पश्यामः। श्रीनिवास महोदय, वेंकटरमण महोदय। नमस्कारः भगिनी। नमस्ते महोदय। तकारान्तः पुल्लिङ्गः गच्छत् शब्दः। तकारान्तः पुल्लिङ्गः गच्छत् शब्दः। गच्छन् गच्छन्तौ गच्छन्तः। गच्छन् गच्छन्तौ गच्छन्तः। हे गच्छन् हे गच्छन्तौ हे गच्छन्तः। हे गच्छन् हे गच्छन्तौ हे गच्छन्तः। गच्छन्तं गच्छन्तौ गच्छतः। गच्छन्तं गच्छन्तौ गच्छतः। गच्छता गच्छद्भ्यां गच्छद्भिः। गच्छता गच्छतां गच्छद्भिः। गच्छते गच्छद्भ्यां गच्छद्भ्यः। गच्छते गच्छद्भ्यां गच्छद्भ्यः। गच्छतः गच्छद्भ्यां गच्छद्भ्यः। गच्छतः गच्छद्भ्यां गच्छतः। गच्छद्भ्यः। गच्छद्भ्यः। धन्यवादः। गच्छतः गच्छतोः गच्छताम्। गच्छतः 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 गच्छताम्। गच्छति गच्छतोः गच्छत्सु। गच्छति गच्छतोः गच्छसु। धन्यवादः महोदय। नन्दी, धन्यवादः। एवं पठन् लिखन् हरत् पचत् इत्यादि शब्दानां रूपाणि अपि भवन्ति, यत्र वयं शत्रुप्रत्ययरूपं पदसङ्ग्रहे ज्ञातवन्तः। लिखन्, गच्छन्, पठन्, पतन्, क्रीडन् इत्यादीनां शब्दरूपाणि एवमेव भवन्ति। अग्रे तत्र दशमपाठस्य अन्वयक्रमं पश्यामः। तत्रादौ कथा कियत् अस्माभिः ज्ञाता इत्यपि पश्यामः। तत्र 100 श्लोकाः बालकाण्डस्य प्रथमे सर्गे सन्ति इति अस्माभिः ज्ञातं। तत्र वाल्मीकेः प्रश्नः, तदर्थं नारदस्य उत्तरम्, एवमेव उत्तररूपेण रामस्य वर्णनं करोति। सः कस्मिन् वंशे जन्म प्राप्तवान् इत्यादिना। ततः दशरथः, पिता दशरथः रामस्य यौवराज्याभिषेकं कर्तुम् इच्छति। तदा कैकेयी वरं पृच्छति। वरं यदा पृच्छति तदानीं दशरथस्य स्थितिः अवर्णनीया भवति। पुनः रामः पितुः वचनानुसारं वनं गच्छति। रामेण सह सीता लक्ष्मणावपि गच्छतः, रामम् अनुगच्छतः। ततः बहु दूरं यावत्
अयोध्यायाः वासिनः रामम् अनुसरन्ति। अनन्तरं रामस्य आज्ञानुसारं सूतं गङ्गाकूले विसर्जयति रामः। ततः शृङ्गवेरपुरे गुहं प्राप्य सः नदीः तरणं कारयति। ततः चित्रकूटं गच्छन्ति रामः, लक्ष्मणः, सीता च। एवं पुत्रशोकेन दह्यमानः दशरथः, तस्य स्मरणेन एव सः मरणं प्राप्नोति। तदानीं वसिष्ठादयः भरताय अभिषेकं कुर्मः इति चिन्तयन्ति, परन्तु भरतः अहं राज्यं न इच्छामि इति राज्यस्य निराकरणं करोति। निराकरणं कृत्वा किम् अकरोत्? रामः यत्र आसीत् तत् स्थानं गत्वा पुनः प्रत्यागच्छतु इति रामं भरतः प्रार्थयति। परन्तु रामः पितुः आज्ञा अस्ति, अतः अहं न आगच्छामि इति उक्त्वा रामः स्वस्य पादुकाद्वयं ददाति। पादुकाद्वयं प्राप्य सः नन्दिग्रामे स्थित्वा शासनं करोति। तदनन्तरं रामः किं करोति? यदि अहम् अत्रैव वसामि चेत् सर्वे तदा आगच्छन्ति इति विचिन्त्य सः दण्डकारण्यं प्रति प्रवेशं करोति। ततः अद्य वर्गे किं ज्ञास्यामः? यदा दण्डकारण्यं प्रविशति तदा सः विराध इत्यादि राक्षसानां संहारं करोति। ततः शरभङ्गसुतीक्ष्णादिमुनीनां दर्शनं प्राप्नोति। ततः तत्र अगस्त्यमुनिः रामस्य वनवासादिकं ज्ञात्वा सः स्वस्य समीपे विद्यमानान् आयुधान् ददाति। ततः किं भवति? यद्यपि अत्र अरण्यकिष्किन्ध सुन्दरकाण्डादि सन्दर्भः, तत्र किं किं जातम् इत्यादि पुनः रामराज्यवर्णनम् अस्माकम् अत्र सिलेबस् मध्ये पाठ्यक्रमे नास्ति, परन्तु तत्र इतः 43 to 97 एते सन्दर्भाः वर्णिताः प्रथमे सर्गे। ततः फलश्रुतिश्लोकः अस्माकं सिलेबस् मध्ये अस्ति। तर्हि अद्य कुत्र विराधादि दण्डकारण्यं प्रविश्य किं करोति इति पश्यामः। प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः। एना भगिनी पदविभागं। नमस्ते। नमस्ते। प्रविश्य तु महारण्यं रामः राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं च अपि अगस्त्यं च अगस्त्य भ्रातरं तथा। सम्यक् भगिनी, धन्यवादः। धन्यवादः। अत्र यदि अवलोकयन्ति, प्रविश्य पुनः हत्वा इत्यपि किमस्ति? क्रियां सूचयतः, तथापि मुख्यं क्रियापदं भवति ददर्श इति। एवमेव महारण्यं, महा अरण्यं सवर्णदीर्घसन्धिः, महारण्यं। रामः इति विभागः करणीयः। चाप्यगस्त्यं च अपि, चापि इति सवर्णदीर्घसन्धिः, अपि अगस्त्यं, अप्यगस्त्यं यण् सन्धिः। अगस्त्यस्य भ्रातरम् अगस्त्यभ्रातरम् एवं भवति। सो अन्वयं पश्यामः। पार्वती भगिनी। ददर्श। ददर्श। नमस्ते भगिनी। नमस्ते। ददर्श सम्यक्।
हत्वा कः ददर्श? कः ददर्श? रामः ददर्श। रामः ददर्श। कीदृशः रामः ददर्श? राजीवलोचनः रामः। सम्यक्। कं ददर्श? शरभङ्गं, सुतीक्ष्णम्, अगस्त्यम्, अगस्त्यभ्रातरम्। सम्यक्। तत्र चतुर्णामपि नाम अस्ति, अतः पुनः कं ददर्श पुनः कं ददर्श इति प्रश्नं कर्तुं शक्नुमः। अस्तु, किं कृत्वा ददर्श? राक्षसं हत्वा, विराधं राक्षसं हत्वा। ततः पूर्वं कुत्र गच्छति सः? महारण्यं प्रविश्य। सम्यक्, महारण्यं प्रविश्य। पुनः किं कृत्वा ददर्श? विराधं राक्षसं हत्वा। विराधं राक्षसं हत्वा। सम्यक्, धन्यवादः भगिनी। धन्यवादः। इदानीं तस्य विवरणं पश्यामः एकैकशः। एवम् अस्य अन्वयः अन्वयार्थं च ज्ञातवन्तः। ददर्श, अपश्यत् इति अर्थः। कः? रामः। रामः दशरथनन्दनः अथवा लक्ष्मणाग्रजः इत्यपि वयं स्वीकर्तुं शक्नुमः। राजीवलोचनः, तत्र रामस्य विशेषणमस्ति, अतः कीदृशः रामः? राजीवलोचनः। लोचनं नाम नयनं, नेत्रम् इति अर्थः। यस्य नेत्रे राजीवं कमलम् इव अस्ति, कमलमिव स्तः, सः राजीवलोचनः। अत्र सर्वदा किं कुर्मः? आदौ क्रियापदम् अन्वेषणं कुर्मः, आफ्टर् दट् कर्तृपद। कर्ता अपेक्षते खलु क्रियां कर्तुं, सो वी हैव टू आइडेंटिफाई कर्तृपद। आफ्टर् दट् कर्मपद, wherever the visheshanas are there according to that we have to add questions and get the answer. So here karta is Rama. The visheshanas of Rama is Rajiva Lochanah. Saha kam dadarsha, किमपि दृष्टवान्. किं दृष्टवान्? शरभङ्गं, सुतीक्ष्णम्, अगस्त्यम्, अगस्त्यभ्रातरम्। एते सर्वे अपि ऋषयः भवन्ति। एतान् सर्वान् अपि सः ददर्श, सः रामः ददर्श। किं कृत्वा ददर्श? कदा दृष्टवान् एतान्? यदा महारण्यं दण्डकारण्यं प्रविष्टवान्। महारण्यं दण्डकारण्यं प्रविष्टवान्, तदा एतान् मुनीन् अथवा ऋषीन् दृष्टवान्। पुनः किं कृत्वा? राक्षसं विराधं हत्वा। विराधः नाम कश्चन राक्षसः, तं हत्वा एतान् मुनीन् दृष्ट्वा मुनीन् सः अपश्यत् इति। सम्पूर्णम् अन्वयं पश्यामः। राजीवलोचनः रामः महारण्यं प्रविश्य राक्षसं विराधं हत्वा शरभङ्गं सुतीक्ष्णम् अगस्त्यम् अगस्त्यभ्रातरञ्च ददर्श। अत्र कुत्र अपि इति त्यक्तमस्ति। सुतीक्ष्णम् अगस्त्यभ्रातरम् अपि ददर्श इति कर्तुं शक्नुमः। तत्र तात्पर्यं किम् इति चेत्, सः दण्डकारण्यं प्रविशति। दण्डकारण्यं कीदृशमासीत्? बहु किं महारण्यम् इत्युक्ते यत्र प्रकाशः अपि न प्राप्यते तादृशं यदि प्रवेशं कुर्मः भीतिः भवति, तादृशम् आसीत् दण्डकारण्यं। तादृशं सः अरण्यं रामः सीतालक्ष्मणाभ्यां सह प्रविष्टवान्। तत्र कानने किं बहवः राक्षसाः आसन्। यथा राक्षसानां संख्या आसीत्, तथैव ये होमहवनादिकं कुर्वन्तः तत्र ऋषयः अपि तत्रैव निवसन्ति स्म। ते राक्षसाः किं कुर्वन्ति?
यदा एते होमादिकं यज्ञादिकं कुर्वन्ति स्म सर्वदा तस्य हानिम् उत्पादयन्ति स्म राक्षसाः। अतः जनकण्टकाः आसन् एते राक्षसाः। तेषु विराध इति कस्यचित् राक्षसस्य नाम, विराधनामकं राक्षसं रामः हतवान्। रामः तं राक्षसं मारितवान्। ततः सः अग्रे शरभङ्गं, सुतीक्ष्णम्, अगस्त्यम्, अगस्त्यभ्रातरम् एतान् मुनीन् पश्यति। एतेषां मुनीनां दर्शनानन्तरं किम् अभवत् इति अत्र उक्तम्। अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनं, खड्गं च परमप्रीतस्तूणी चाक्षयसायकौ। अमृता भगिनी पदविभागं करोतु। नमस्ते मैम। नमस्ते। अगस्त्यवचन च एव जग्राह ऐन्द्रं सरासनं संगं च परमप्रीतः तूणी च अक्षयसायकौ। धन्यवादः भगिनी। धन्यवादः। अत्रापि अवलोकयामः चेत् सन्धिः अस्ति। कुत्र अस्ति सन्धिः? अगस्त्यवचनात् च इत्यत्रापि सन्धिः अस्ति, व्यञ्जनसन्धिः। च एव, चैव वृद्धिसन्धिः। ऐकारः अस्ति चेत् वृद्धिः आगच्छति, ऐ औ वृद्धिसन्धिः। सो अगस्त्यवचनात् च एव जग्राह ऐन्द्रम्, ऐन्द्रम् इति भवेत्, जग्राह ऐन्द्रं। शरासनं, शरासनम् इत्यत्र सन्धिः सवर्णदीर्घसन्धिः। शर आसनं, शरासनम्। एवमेव खड्गं, खड्गं, खड्गं पुनः किं च परमप्रीतः तूणी च अक्षयसायकौ। अत्र अक्षयसायकौ इत्यत्र द्विवचनम् अस्ति। अतः प्रश्नं कथं करणीयम् इत्यपि अस्माभिः चिन्तनीयम्। इदानीम् अन्वयम् अन्वयार्थं च पश्यामः। सुब्रह्मण्यन् महोदय। नमस्ते भगिनी। नमस्ते। क्रियापदं किम् अस्ति? जग्राह। जग्राह, सम्यक्। कः जग्राह? रामः अत्र अध्याहारः न, तत्र रामस्य एकं विशेषणमपि अस्ति। जग्राह इन्द्रं च खड्गं च परमप्रीतः तूणी च अक्षयसायकौ। प्रथमा विभक्ति एकवचनरूपं किम् अस्ति? परमप्रीतः। सम्यक्, परमप्रीतः। प्रीतः। किं जग्राह? ऐन्द्रं। सम्यक्, ऐन्द्रं जग्राह। ऐन्द्रं जग्राह। जग्राह। तत्र अन्यत् किं किं जग्राह? पुनः किं जग्राह? खड्गं। खड्गं, सम्यक्। पुनः किं? पुनः के जग्राह। अक्षयसायकौ। अत्र अक्षयसायकौ इति कस्यचित् विशेषणम् अस्ति। विशेषणम् अस्तु। के जग्राह। जग्राह। ईकारान्तशब्दं किमपि दृश्यते वा अत्र? तूणी। तूणी, सम्यक्। कीदृशौ तूणी? अक्षयतूणी। अक्षयसायकौ तूणी। सम्यक्। कस्मात् जग्राह? अगस्त्यवचनात् जग्राह। सम्यक्, अगस्त्यवचनात् जग्राह।
धन्यवादः महोदय। धन्यवादः भगिनी। एवं तत्र अगस्त्यवचनात् सः खड्गम् इत्यादिकं प्राप्नोति। जग्राह अगृह्णात् प्राप्तवान् अथवा स्वीकृतवान् इत्यपि वयं अर्थं कल्पयितुं शक्नुमः। परमप्रीतः कः जग्राह? परमप्रीतः सन्तुष्टः यः who was extremely happy कः सः? रामः। किं जग्राह? ऐन्द्रं शरासनम्। ऐन्द्रं नाम इन्द्रस्य इदम् ऐन्द्रम् इति भवति। इन्द्रस्य धनुः जग्राह शरासनं जग्राह। पुनः किं? खड्गं। खड्गं नाम असिः इति अपि किं पर्यायपदमस्ति। असिं जग्राह। पुनः के? तूणी। तूणी नाम वेर् we put arrows। शराधारः इति अर्थः। शराधारौ तूणी इति द्विवचनम्, अतः शराधारौ। एवमेव शराधारस्य विशेषणं किमस्ति? अक्षयसायकौ। अक्षयसायकौ इत्युक्ते अक्षयम् इत्युक्ते यस्य नाशः नास्ति अथवा विच इस् इन्फैनैट् इति वदामः खलु, तद्वत् अक्षयसायकौ। न क्षीयते इति अक्षयम्। अक्षयसायकौ यत्र बाणानां नाशः अथवा अन्त्यं नास्ति तादृशौ तूणी। कस्मात् जग्राह? अगस्त्यवचनात्। अगस्त्यवचनात् अगस्त्यः रामस्य वनवासादिकं कथां श्रुत्वा सः एतद् स्वीकरणीयम् इति कथयति, अतः अगस्त्यवचनात् जग्राह। अन्वयं पश्यामः। परमप्रीतः अत्र कस्यापि नाम नास्ति, अतः रामः इति अध्याहारः कर्तुं शक्यः। परमप्रीतः रामः अगस्त्यवचनात् ऐन्द्रं शरासनं खड्गं च अक्षयसायकौ तूणी च जग्राह। अगस्त्यवचनात् एव इति तत्र एव त्यक्तमस्ति। परमप्रीतः रामः अगस्त्यवचनात् एव ऐन्द्रं शरासनं खड्गं च अक्षयसायकौ तूणी च जग्राह। अगस्त्यः तात्पर्यं किं सामान्य संक्षेपरूपेण इति चेत्, रामस्य वनवासवृत्तान्तम् अगस्त्यमुनिः ज्ञास्यति, अतः तेन बहुकालात् पूर्वम् इन्द्रस्य सकाशात् किं शरं खड्गम् इत्यादि केचन आयुधाः प्राप्ताः आसन्। अतः तान् आयुधान् कान् शरं खड्गं तूणी इत्यादीन् आयुधान् सः रामाय ददाति। किमर्थम्? अग्रे एवं दण्डकारण्यम् इति मुनिः जानाति, अगस्त्यमुनिः जानाति, अतः रामस्य कृते उपयोगाय भवति इति विचिन्त्य सः इन्द्रात् प्राप्तान् शरं खड्गं तूणी च दत्तवान्। अत्र अगस्त्यमुनेः किमस्ति? समाधानम् अथवा योग्या एव मया एतानि दत्तानि इत्यपि अगस्त्यमुनेः समाधानं वर्तते, अथवा सः सन्तुष्टः अस्ति, योग्याय इदं दत्तम् इति। आयुधान् प्राप्य रामः अपि अत्र सन्तुष्टः अस्ति। एवं तत्र अग्रे कथा भवति। दण्डकारण्यं प्रविशतः अनन्तरं किष्किन्धा तत्र बहून् राक्षसान् संहृत्य किष्किन्धां गच्छन्ति। ततः एवं सुन्दरकाण्डे हनुमतः दर्शनं, सुग्रीवेन सह सख्यं, ततः
सुग्रीवस्य पुनः राज्याभिषेकः, ततः वानराणां सहायेन लङ्कां गच्छन्ति। लङ्कां गत्वा तत्र किं भवति, रामरावणयोः युद्धं भवति। एवं पुनः ततः तत्र लङ्कायां विभीषणं राजारूपेण अभिषिच्य पुनः आगच्छन्ति, पुनः अयोध्यां प्रत्यागच्छन्ति। तत्र पूर्वं नन्दिग्रामं गत्वा भरतं दृष्ट्वा, अन्यथा सः भरतः किम् उक्तवान्, अहं भवान् यदि 14 वर्षाणि समाप्य न आगच्छति तर्हि अहम् अग्निं प्रविशामि इति उक्तवान् भवति। अतः नन्दिग्रामं तत्र लक्ष्मणं सूचयित्वा क्षम्यताम्, आञ्जनेयं सूचयित्वा प्रेषयन्ति। ततः पुनः अयोध्यायां श्रीरामस्य पट्टाभिषेकः भवति। ततः रामराज्यस्य वर्णनम् अस्ति। न चाग्निजं भयं किञ्चित् नाप्नुमज्जन्ति जन्तवः इत्यादि श्लोकैः रामराज्यस्य वर्णनम् अस्ति। ततः यथा सर्वत्र फलश्रुतिः भवति, तद्वत् अत्रापि फलश्रुतिः अस्ति। किम् इति चेत्, एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते इति तत्र एकः फलश्रुतिश्लोकः। स्वर्णा भगिनी पदविभागं करोतु। राम राम भगिनी। राम राम राम। एतत् आख्यानम् आयुष्यं पठन् रामायणं नरः सुपुत्रपौत्रः गणः प्रेत्य स्वर्गे महीयते। धन्यवादः भगिनी। धन्यवादः। अत्रापि अस्मिन् श्लोके अपि सन्धिः अस्ति। एतदाख्यानं व्यञ्जनसन्धिः अस्ति अत्र। आयुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य गुणसन्धिः स्वर्गे महीयते विराजते इति अर्थः। श्रीनिवास महोदय। आम्। अत्र क्रियापदं किमस्ति? एतत् आख्यानं क्रियापदं पठन् इत्यपि क्रियापदं, परन्तु मुख्यं क्रियापदं प्रेत्य इत्यपि मुख्यं न। महीयते। सम्यक्, महीयते। कः महीयते? स्वर्गे रामायण सपुत्रपौत्र सगणः तस्य विशेषणानि। सगणः विशेषणं, विशेषं किम्? विशेषणं सुपुत्रपौत्र नरः इति विशेषणं। नरः विशेषणं। कीदृशः नरः? सुपुत्रपौत्र सम्यक्। पुनः कीदृशः? सगणः। पुनः कीदृशः? नरः किं कुर्वन् अस्ति? इदानीम् एकां क्रियां स्वीकर्तुं शक्नोति। किं पुनः कीदृशः? एतद् व्याख्यानं न, पठन्। किं पठन्? रामायणं पठन्। तस्मात् पूर्वं किमस्ति? एतत् व्याख्यानम् आयुष्यम्। एतत् आख्यानं
आख्यानं किं what was the story? स्टोरी रामायणं सम्यक् रामायणं कीदृशं रामायणं कीदृशं रामायणम् आख्यानम् आयुष्यं सम्यक् आयुष्यं आयुष्यं कदा महीयते प्रेत्य स्वर्गे महीयते स्वर्गे प्रेत्य प्रेत्य। महीयते प्रेत्य कुत्र महीयते स्वर्गे स्वर्गे महीयते धन्यवादः महोदय आम्। इदानीं सम्पूर्णं पश्यामः तत्र क्रियापदं किम् अस्ति महीयते इति मुख्यं क्रियापदं यद्यपि पठन् प्रेत्य इत्यपि क्रियामेव सूचयतः परन्तु महीयते इति मुख्यं क्रियापदं पठन् प्रेत्य इति अङ्गभूतं क्रियापदं महीयते कः महीयते नरः महीयते कीदृशः नरः नरस्य विशेषणम् अस्ति नरः नाम मनुष्यः कीदृशः मनुष्यः सपुत्रपौत्रः सपुत्रपौत्रः पुत्रः स्वस्य हिस् ओन् चैल्ड् पुनः पौत्रः पौत्रः ग्रांड चिल्ड्रन् सपुत्रपौत्रः पुत्रपौत्रादि सहितः पुनः कीदृशः सगणः अत्र सगणः इत्यनेन कदाचित् किं सेवकाः अपि अन्तर्गताः भवन्ति बान्धवाः अपि अन्तर्गताः भवन्ति कदाचित् स्वस्य अनुयायिनः ते अपि सगणः इत्यनेन ते सर्वे अपि अन्तर्भवितुं शक्नुवन्ति कीदृशः नरः सपुत्रपौत्रः सगणः सगणः पुनः कीदृशः पठन् इति अस्ति पठन् यः पठति अथवा पारायणं करोति तादृशः किं पठन् एतत् आख्यानम् आख्यानं नाम स्टोरी कथा इति अर्थः एतत् आख्यानं किम् आख्यानं तत् रामायणं यः एतद् रामायणं पठन् तत्र रामायणं कीदृशमस्ति आयुष्यम् अस्ति आयुष्यं नाम यस्य पठनेन आयुः वर्धते तादृशं रामायणम् आख्यानं पठन् सः प्रेत्य इत्युक्ते मरणानन्तरं मरणात् परं सः स्वर्गे महीयते स्वर्गलोके सः महीयते महीयते इत्युक्ते विराजते इत्यपि अर्थः तर्हि सम्पूर्णम् अन्वयं पश्यामः एतत् आख्यानम् आयुष्यं रामायणं पठन् सपुत्रपौत्रः सगणः नरः प्रेत्य स्वर्गे महीयते इति एषः श्लोकः तावत् रामायणस्य पठनेन किं फलं प्राप्नुमः इति संक्षेपेण सूचयति किम् इदं रामायणम् आख्यानं किमस्ति तत् आयुर्वर्धकम् अस्ति अतः यः प्रतिदिनम् अस्य पारायणम् अथवा एतद् आख्यानं पठति सः मरणात् परं यदा देहत्यागानन्तरं सः पुत्रपौत्रादिभिः सह एवमेव बन्धुबान्धवैः सह स्वर्गलोके सर्वैः पूजितः भवति महीयते इत्यत्र पूजितः भवति अथवा विराजते इति अर्थं स्वीकर्तुं शक्नुमः एतावता संक्षेपेण अस्माभिः रामायणस्य कथा ज्ञाता एवमेव अभ्यासं कुर्मः यदा एवम् अर्थं ज्ञास्यामः ततः परम् अभ्यासः अस्माकं कर्तव्यं भवति अतः अभ्यासं कुर्मः प्रतिदिनं कानिचन श्लोकान् अपि पठामः अग्रे समस्या इति अस्माकं प्रत्येकं पाठे तत्र
समस्या इति अस्ति प्रायः पंचम सेक्शन इति मन्ये आम् चतुर्थ सेक्शन मध्ये समस्या इति भवति आदौ समस्या नाम का अथवा कथं भवति किं करणीयं तत्र इति पश्यामः what we have to do समस्या नाम riddles some of the sentence they may give किं भवति तत्र वाक्यं भवति तस्य वाक्यस्य पठनेन अर्थः न ज्ञायते after reading a sentence we don't get the what was exactly it is conveying we don't get that so what we have to do means we have to add some other sentence then we will get the riddle will be solved or we have to we have to take some of the words here and there then also we will get the answer for that riddle or after inserting whatever we knew that adhyahara after doing adhyahara in some sentence we also get the answer for the of the riddle or padasya bhinnarthena vakya samanvayah so we all know there are for one word in Sanskrit so many synonyms are there so instead of taking different meaning also we can get the we can solve the problem so evam etadrisha marganusareण वयं समस्यायाः समाधानं प्राप्नुमः we get to know the what is the exact meaning of the shloka so let us go one by one so here we have one samasya is there what is that varshasyaikam dinam gauri pativaktram na pashyati in a year Gauri, Parvati, he don't see his husband's face. Kim asmabhihi tu chitreshu sarvatra Shiva Parvatyoh chitram yugapat. Together only we see. But atra kim asti? Varshasya ekasmin dine Gauri patyuhu vaktram na pashyati iti asti. Katham bhavitum arhati iti अस्माकम् इदानीं समस्या अस्ति समस्यायाः परिहारः करणीयः तत्र आदौ वर्षस्य एकं वर्षस्यैकं वृद्धिसन्धिः पतिः परमेश्वरः अथवा शिवः पत्युः वक्त्रं पतिवक्त्रं तस्य मुखं गौरी न पश्यति वर्षे एकस्मिन् दिने पत्युः वक्त्रं न पश्यति इति अस्य वाक्यस्य सामान्यः अर्थः उत्तरम् अथवा समस्यायाः परिहारः कथं क्रियते भाद्रपद शुक्ल चतुर्थ्यां तु चन्द्रदर्शनशङ्कया तत्र भाद्रपद मासे गणेशचतुर्थी सन्दर्भे गणेशचतुर्थी दिने यः चन्द्रः आकाशे दृश्यते सः चन्द्रः न द्रष्टव्यः इति ज्येष्ठाः वदन्ति किमर्थम् इति चेत् चतुर्थी दिनस्य चन्द्रदर्शनेन अपवादः तत्र अस्माभिः अपराधः न कृतः बट आल्सो सम् अपवाद वी गेट अतः तादृश शङ्कया यदि अपवादः मयि आगच्छति इति शङ्कया भीत्या पार्वती पतिवक्त्रं न पश्यति इति समस्यायाः समाधानम् अत्र भाद्रपदमासे शुक्लपक्षे चतुर्थी
चतुर्थी तिथौ इति भाद्रपदशुक्लचतुर्थ्याम् इति युगपद् दत्तं। चन्द्रदर्शनशङ्कया, चन्द्रस्य दर्शनं, तत्र शिवस्य शिरसि चन्द्रः अस्ति, सः अपि चतुर्थी दिने चन्द्रस्य यद् गात्रं भवति तेन गात्रेण तत्तुल्यगात्रेण शिवस्य शिरसि अस्ति। अतः चन्द्रदर्शनशङ्कया पार्वती वर्षस्य एकस्मिन् दिने पत्युः वक्त्रं न पश्यति इति समस्यायाः समाधानम्। वर्षस्यैकं दिनं गौरी पतिवक्त्रं न पश्यति, भाद्रपदशुक्लचतुर्थ्यां तु चन्द्रदर्शनशङ्कया इति। द्वितीयं पश्यामः। तातेन कथितं पुत्र लेखं लिखममाज्ञया, न तेन लिखितो लेखः पितुराज्ञा न लोपिता। अत्र सामान्यार्थः यदि श्लोकं पश्यामः, what is the meaning we get means तातेन, पिता पुत्रं वदति, the father tells to his son, मम आज्ञा अस्ति, भवान् त्वं, हे पुत्र, त्वं पत्रं लिख, you have to write a letter, न तेन लिखितो लेखः, न तेन लेखः न लिखितः, but son has not written the letter. पितुराज्ञा न लोपिता, पितुः आज्ञा अपि न लोपिता, but he has not crossed or his father's words or order, न लोपिता। तत्र पितुः आज्ञायां लोपः न जातः, अर्थात् सः पत्रं लिखितवान् इति अर्थः। कथं शक्यते? अत्र न तेन लिखितो लेखः इत्यत्रापि सः he has not written the letter इति स्पष्टम् उक्तं, तथापि पितुराज्ञा न लोपिता कथं भवितुं शक्यते इति समस्या अस्ति। तत्र आदौ कुत्र सन्धिः कुत्र अस्ति इति पश्यामः। मम आज्ञया, मम आज्ञया सवर्णदीर्घसन्धिः, एवमेव पितुः आज्ञा, पितुराज्ञा, अत्र विसर्गसन्धिः अस्ति। इदानीं समस्यायाः समाधानम् अस्माभिः प्राप्तव्यम्। अतः तृतीयां पङ्क्तिं स्वीकुर्मः। न तेन लिखितो लेखः इति, न तेन लेखः लिखितः अथवा तेन लेखः न लिखितः इति अनेन ज्ञायते। अत्र न तेन इति पदमस्ति, न तेन इति पदद्वयम् अस्ति। यदि एतत् पदद्वयं योजयामः, इफ् वी add the both words together, तदानीं किं भवति? न तेन इति अर्थः लभ्यते। न तेन इत्युक्ते विनयेन, अथवा पितुः यदा आज्ञां करोति तदानीम् आम् इति संसूच्य इत्यादिकम् अर्थं प्राप्नुमः। अतः इदानीं किं? न तेन इत्यपेक्षया न तेन इति यदि वयं श्लोके पठामः तदानीं कथं भवति? तातेन कथितं पुत्र लेखं लिख ममाज्ञया, न तेन लिखितो लेखः पितुराज्ञा न लोपिता। तर्हि किं भवति? पिता पुत्रम् आज्ञापयति, किं? लेखं लिख इति। न तेन लिखितो लेखः, न तेन विनयेन सह लेखं लिखितवान्, अनेन पितुः आज्ञा न लोपिता इति। अत्र पदद्वयस्य योजनेन समस्यायाः समाधानं वयं प्राप्तवन्तः। अपरम्, आगतः पाण्डवाः सर्वे दुर्योधनसमीहया, तस्मै गां सुवर्णं च रत्नानि विविधानि च।
Atra, if we observe here, we don't have the Kriyapada in this shloka. Kriyapadam atra nasti. Tarhi Kriyapadam kim iti jnatavyam, one thing. And if we observe here, Agataha is there and Pandavaha. So we can take Pandavaha as Kartrupada. Tarhi Agataha iti kimartham ekavachane asti iti Agataha Pandavaha Agataha. Sarve Pandavaha Agataha Duryodhana Samipam Agataha iti bhavitum shakyate sma. Parantu atra Agataha iti ekavachane asti. यदि श्लोकं पश्यामः चेत् सामान्यार्थः पाण्डवाः सर्वे दुर्योधनसमीपम् आगताः. दुर्योधनः गां सुवर्णं रत्नानि च दत्तवान्. इदा दत्तवान् इति अस्ति. तस्मै इति अस्ति. तर्हि आगतः तस्मै तत्र अन्वयः भवति. परन्तु पाण्डवाः इति अत्र अस्ति चेत् तेभ्यः दत्तवान् इति भवितव्यम् आसीत्. अतः अत्र कथं समस्यायाः समाधानम् इति चेत् तत्र द्वितीयां पङ्क्तिं स्वीकुर्मः. दुर्योधनसमीहय इति वाक्यम् अस्ति. अत्र किं विभागं कुर्मः, पदं विभागं कुर्मः. यथा सर्वे दुः यः धनसमीहय. अत्र दुर्यो इति अस्ति खलु. द रेफा it will become visarga. दुहु. सर्वे दुहु यः धनसमीहय. अत्र सर्वे दुहु इत्यत्र वयं यदि सन्धिं कृत्वा लिखामः, so which sandhi can be happen here means पूर्वरूपसन्धि. पूर्वरूपसन्धि भवितुम् अर्हति. यदि पूर्वरूपसन्धिं कुर्मः तदानीं विभागः कथं भवति? सर्वे अदुः. तत्र सोऽहम् इति स्मरन्ति चेत् सो अहम् अथवा वनेऽस्मिन् वने अस्मिन् इति उदाहरणं स्मरणीयं. तदानीं सर्वे अदुः इति विभागं कुर्मः. Then we have to do sarve aduhu. Aduhu means dattavantaha. So dadhatu bahuvachana rupa. Sarve aduhu. Then if it is pura rupa, we will put avagraha chinha. So sarve aduhu dattavantaha. Idanim yaha iti tu asti. Yaha dhanasamihaya. Idanim yaha iti yadasti. Yaha iti कर्तृपदम्. तर्हि इदानीं कथं अर्थः भवति इति चेत् यः धनसमीहय, धनं प्राप्तुं यः इच्छति, यः धनसमीहय आगतः, यः धनप्राप्ति इच्छुकः आगतः, तस्मै फॉर हिम सर्वे पाण्डवाः, सर्वे ऑल पाण्डवास् किं कृतवन्तः? गां सुवर्णं विविधानि रत्नानि च अदुः. गां सुवर्णं रत्नानि च दत्तवन्तः, पाण्डवाः दत्तवन्तः. एवं अत्र पदविभागेन सह किं कृतं? भिन्नार्थः अस्माभिः प्राप्तः. अतः एवं रूपेण अपि समस्यायाः परिहारं कर्तुं शक्नुमः. चतुर्थ समस्या. 19 स्त्रीणां स्नानार्थं सरयूं गताः, 20 पुनरायाता, 1 व्याघ्रेण भक्षितः. So first we have to know here the numbers. So ekona, ekam, una. So one number is less here. Ekona, eka, una. Una means less. Ekona,
एकोनविंशतिः इत्युक्ते विंशतिः मीन्स् 20. एक ऊनविंशतिः मीन्स् 19. So later in the third line we can see विंशतिः पुनरायाताः. So विंशति means 20. एको व्याघ्रेण भक्षितः. So one has eaten by Vyaghra and 20 they came from river. So what is the Samanya Artha here means एकोनविंशतिः स्त्रीणाम् एकोनविंशतिः आसीत्. ताः सर्वाः so 19 ladies have gone to river. Kimartham Snanartham, to take bath. They went to river. 19 ladies went to river. Ekah Vyagrena Bhakshitah. But while coming, one Ekah Vyagrena, Vyagraha ekam Bhakshitavan. Vimshatihi Punarayataha. So 20 people came back. 20 ladies came back. Punarayataha. Katham bhavitum shakyate. So 19 have gone, but among 19, one was eaten by Vyaghra and they came back with 20. Katham bhavitum arhati? Iti samasya asti. कथं पुनः 20 स्त्रियः आगच्छन्ति इति समस्या. अतः अत्र एकोनविंशतिः स्त्रीणाम् इति यत् प्रथमं सूचितं तत्र अस्माभिः विभागसन्दर्भे भिन्नरूपेण करणीयम्. So how we have to do means एकोनविंशतिः स्त्रीणां. ना means नरः इति अर्थः. ना इत्युक्ते नरः इति अर्थः. So then what we get? एकः नरः and 20 ladies. One man and 20 ladies. तदानीं एकविंशतिः 21 people we get here. So तदानीं किं भवति? 21 जनाः, the members, the people went to river and एकः व्याघ्रेण भक्षितः. So ekah means, so exactly we know the eka refers to the man itself. Ekah, that single man was eaten by Vyaghra and vimshatihi punarayataha. The 20 ladies came back iti arthah bhavati. Tarhi idanim pashyaमः चेत् तत्र स्त्रीणां विंशतिः एकः नरः स्नानार्थं गताः. तेषु एकः नरः व्याघ्रेण भक्षितः. 20 स्त्रियः पुनः आगताः इति. अत्र अस्यां समस्यायां शब्दस्य भिन्नार्थस्वीकारेण समस्यायाः परिहारः कृतः. अन्तिमं पञ्चमम् एकं पश्यामः. अहं च त्वं च राजेन्द्र लोकनाथौ उभावपि बहुव्रीहिरहं राजन् षष्ठी तत्पुरुषो भवान् इति. अत्र भिक्षुकः राजानम् एवं वदति. अहम् इत्यनेन अत्र भिक्षुकः, त्वम् इत्यनेन राजा. भिक्षुकः राजानं वदति. किम् इति? हे राजेन्द्र, अहं तथा भवान् उभावपि, उभौ अपि उभावपि अयादिसन्धिः, आवां द्वावपि लोकनाथौ स्वः. We both are लोकनाथ. परन्तु बहुव्रीहिरहम्, अहं तु बहुव्रीहिः, भवान् षष्ठी तत्पुरुषः इति वदति. अत्र बहुव्रीहिः इत्यनेन समासः उच्यते. बहुव्रीहि समासः षष्ठी तत्पुरुष समासः इति. तर्हि कथं लोकनाथौ इति चेत् तत्र समास लोकनाथ इति शब्दस्य
समासेन सम्बन्धः अस्ति। तत्र लोकनाथः इत्यत्र बहुव्रीहिसमासं कुर्मः चेत् भिक्षुकः इत्यर्थः भवति। षष्ठी तत्पुरुषरूपेण समासविग्रहः क्रियते चेत् राजा इत्यस्य अर्थं प्राप्नुमः। कथम् इति चेत् यदि बहुव्रीहिसमासं कुर्मः चेत् लोकः नाथः यस्य, लोकः मीन्स् हियर् पीपल्, जनाः इति अर्थः। लोकः नाथः यस्य, यस्य जनाः एव पोषकाः भवन्ति। So for bhikshuk, for beggar, the people will be the caretaker, or यदि भिक्षां दद्मः तर्हि सः तस्य जीवनं भवति। So लोकः नाथः यस्य, जनाः यस्य पोषकाः, यस्य स्वामी सः लोकनाथः, that is भिक्षुक। लोकानां नाथः इति षष्ठी तत्पुरुषः। लोकानां नाथः, यः जनानां नाथः, अधिपतिः, यजमानः, सः लोकनाथः, that is राजा। अतः अत्र किं समासेन व्याकरणविशेषरूपेण समस्यायाः परिहारः कृतः। अहञ्च त्वञ्च राजेन्द्र लोकनाथौ उभावपि बहुव्रीहिरहं राजन् षष्ठी तत्पुरुषो भवान् इति। अतः बहुव्रीहि समासेन भिक्षुकः उच्यते, षष्ठी तत्पुरुष समासेन राजा अत्र विवक्षितः भवति। एवं समस्याः दृष्टवन्तः। अद्य किं किं पठितं? गच्छत् शब्दरूपाणि ज्ञातवन्तः। अन्वयक्रमे दशमः पाठः ज्ञातः, दृष्टः। तेन अन्वयक्रमः इति यः भागः अस्ति, we have completed all the अन्वयक्रम from syllabus and samasya. So 1 to 5 lessons we have completed in samasya. प्रश्नाः सन्ति चेत् प्रष्टुम् अर्हन्ति। स्वर्णा भगिनी, कः प्रश्नः? Namaste Bhagini. नमस्ते। In the exercise, page number 119, sixth exercise, one shloka is given for Anvayartha. There, Lobhat word is repeated 3 times. So, should we have to use the word Lobhat in Anvayakrama all the 3 times, or is it sufficient to use only 1 time? Like that, I have a doubt. In where Bhagini? In which lesson? 6th lesson exercise. Prashnaha. लोभात् क्रोधः प्रभवति, लोभात् कामः प्रजायते, लोभात् मोहश्च नाशश्च लोभः पापस्य कारणम्। 116. 6th lesson, right? 6th lesson. In Kannada book it is 119. I don't know about English. 1 minute. तत्र श्लोके वा कुत्र अस्ति प्रश्नः? Where you have exactly? I have a doubt whether since Lobhat word is repeated 3 times, while writing Anvaya Krama, whether we have to use Lobhat 3 times only, or only if we use 1 time, is it sufficient? No, actually we can use because Lobhat only what all happens is given there. So better if we use that for continuously. Okay. So apibati iti katham bhavati? Apibat iti bhavati khalo langlakara. Lebantam nasti. Apibati iti lebantam nasti. Apiya can be lebanta. Yudhishthira. So in the samasya, agatah pandavas sarve.
So there the question is, can we take only Yudhishthira? परन्तु सर्वे पाण्डवाः इति बहुवचनम् अस्ति, साक्षात् श्लोके एव बहुवचनम् अस्ति, अतः तत्र कथं पुनः आगतः इति एकवचनम् अस्ति. So if we observe there, Duryodhana Samihaya, seeing that word, we think that the Pandavas went to Duryodhana and they ask Gam, Suvarnam, Ratnam. We get the simple meaning like that, but the exact meaning was someone who wants money. He came to Pandavas and he got all those Gam, Suvarnam, Ratnam. He got all those things from Pandava. This was the meaning hidden in the Samasya. Pandaveshu, Pandavanam Madhye, we can take among the Pandavas. Anye prashnaha yadi na santi tarhi समापयितुं शक्नुमः. या एतावता वयं we have completed sandhi, bhashabhyasa and anvayakrama. We have completed, and so by next class we will complete samasya also. Kavyakatha iti yad asti, please go through all the kavyakathas from each lesson and note down the difficulties or difficult words or difficult meanings, whatever. Please note them, and in one day, 1 or 2 classes, we can complete that Kavyakatha section. So please go through the textbook and check Kavyakatha. And also you have to learn, or you have to study by yourself the Padasangraha and Sangrahya Vishaya Lokoktis. तावता इदानीं डिसेम्बर् मासः, केचन फेब्रवरी मासे एव परीक्षां लेखितुम् इच्छन्ति. So please prepare yourself. If you have any doubts, we can discuss in the class. धन्यवादाः. राम राम राम. पुनर्मिलामः.